सास्याननमण्डलम् उद्यद्दक्षिणदोर्दण्डं हनुमन्तं विचिन्तये। स्तोत्रम् हनुमान् श्रीप्रदो वायुपुत्रो रुद्रो न योजनः अमृत्युर्वीरवीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुणाकारो वीरो निधिपतिर्मुनिः पिण्डाक्षो वरदो वाग्मी सीताशोकविनाशनः शिवः सर्वत्परो व्यक्तो व्यक्ताव्यक्तो धराधरः पिण्डकेशः पिण्डरोमा श्रुतिगम्यः सनातनः अनादिर्भगवान् देव्यो विश्वहेतुर्नराश्रयः आरोग्यकर्ता विश्वेषु विश्वनाथो हरीश्वरः भक्तो रामो रामभक्तः कल्याणप्रकृतीश्वरः विश्वम्भरो विश्वमूर्ते विश्वाकारोऽथ विश्वपः विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वधरो रविः विश्वज्येष्ठो विश्वगम्यो विश्वज्ञेयः कलाधरः लवङ्गमङ्गविश्रेष्ठो ज्येष्ठो वीर्यो वनेचरः बालो वृद्धो युवा तत्त्वं तत्त्वगम्यः सखाव्यजः अञ्जनासूनुरव्यक्रो ग्रामस्यातो धराधरः भूर्भुवस्वर्महल्लोको जनो लोकस्तपोव्ययः सत्यमोङ्कारगम्यश्च प्रणवो व्यापको मनः शिवधर्मप्रतिष्ठाता रामेष्टः फल्गुनप्रियः गोष्पदीकृतवारीशः पूर्णकामो धरापतिः रक्षोज्ञः पुण्डरीकाक्षः शरणागतवत्सलः जानकी प्राणदाता च रक्षः प्राणापहारकः पूर्णः सत्यः पीतवासा दिवाकरसमप्रभः द्रोणहर्ता शक्तिनीता शक्तिराक्षसमारकः अक्षज्ञो रामदूतश्च साकिनी जीविताहरः बभूकारः ताराते गर्वपर्वतमर्दनः हेतुस्त्वहेतुः प्रांशुश्च विश्वकर्ता जगद्गुरुः जगन्नाथो जगन्नेता जगदीशो जनेश्वरः जगत्श्रितो हरिश्रीशो गरुडस्मयभञ्जकः पार्थध्वजो वायुपुत्रस्थितपुच्छो मितप्रभः ब्रह्मपुच्छः परब्रह्मपुच्छो रामेशकारकः सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरञ्जीवी प्रसन्नश्च सदाशिवः सन्मतिः सत्कृतिर्भुक्तिमुक्तिदत्कीर्तिदायकः कीर्तिः कीर्तिप्रदश्चैव समुद्रः श्रीप्रदः शिवः पुरधिक्रमणो देवः संसारभयनाशनः वालिबन्धनकृत् विश्वजेता विश्वप्रतिष्ठितः लङ्कारिकालपुरुषो लङ्केशगृहभञ्जनः भूतावासो वासुदेवो वसुः त्रिभुवनेश्वरः श्रीरामरूपः कृष्णस्तु लङ्काप्रासादभञ्जनः कृष्णः कृष्णस्तु तस्शान्तः शान्तिदो विश्वभावनः विश्वभोक्ताथमारज्ञो ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगोलाङ्गुलीमानी लामूलाहतराक्षसः समीरतनुजो वीरो वीरमारो जयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्तिः पुण्यगीतिः जगत्पावनपावनः देवी सोमितरोमाधरामभक्तविधायकः ध्याता ध्येयो जगत्साक्षी चेता चैतन्यविग्रहः ज्ञानदः प्राणो जगत्प्राणः समीरणः विभीषणप्रियः शूरः पिप्पलाश्रयसिद्धिदः सिद्धः सिद्धाश्रयः कालः कालभक्षकपूजितः लङ्केशनिधनस्थायी लङ्कादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रश्च कालाग्निप्रलयान्तकः कपिलः कपिशः पुण्यरातिर्द्वादशराशिगः सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मणप्राणदाता च सीता जीवनहेतुकः रामध्यायी ऋषिकेशो विष्णुभक्तो जटीवने देवारिदर्पहाहोता धाता कर्ता जगत्प्रभुः नगरग्रामपालश्च शुद्धो बुद्धो निरन्तरः
बुद्धो यातु